श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द दशकं 56 काली अनुग्रहम् रुचिरकम्पितकुण्डलमण्डलः सुचिरमीशननर्तितपन्नगे अमरताडितदुन्दुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमथन् पदपङ्गरुहाचिरं व्यहरथः करतालमनोहरम् त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपाथसि फणिपदाववसीदधि सन्नताः तदबलास्तव माधवपादयोः अयि पुरैव चिराय परिसृत त्वदनुभाव विलीनहृदोहिताः मुनिभिरप्यनवाप्य पथैस्तवैः नुनुवुरीश भवन्तम् अयन्त्रितम् फणिवधूगणभक्तिविलोकन प्रविकसत्करुणाकुलचेतसां फणिपतिर्भवताच्युतजीवितः त्वयि समर्पितमूर्तिरवानमते रमणकं व्रजवारिधिमध्यगं फणिरिपुर्न करोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समम् फणिवधूजनदत्तमणिव्रजज्वलितहारदुकूलविभूषितः तटकदैः प्रमदाश्रुविमिश्रितैः समगता स्वजनैर्दिवसावधौ निशिपुनस्तमसा व्रजमन्दिरं व्रजितुम् अक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्धसमन्ततः प्रबुधितानथ पालय पालयेति उदयद् आर्तरवान् पशुपालकान् अवितुमाशुपपाथ महानलं किमिह चित्रम् अयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्रीहरये नमः।